केन्द्रीय संस्कृत विश्वविद्यालयस्य मुक्त स्वाध्याय पीठस्य शृंगेरी स्वाध्याय केन्द्रस्य प्रस्तुतिः स्वाध्याय पाठः ध्वनिपाठः। सृष्टिस्रष्टुराद्या वहति विधिहुतं याह वीर्या च होत्री ये द्वे कालं विधत्तः श्रुतिविषयगुणा या स्थिता व्याप्य विश्वं या माहुः सर्वबीजप्रकृतिरित्येया प्राणिनः प्राणवन्तः प्रत्यक्षाभिप्रपन्नस्तनुभिरवतु वस्ताभिरष्टाभिरीशः। शकुन्तला आत्मगतं बलवान् खलु मे अभिनिवेशः इदानीमपि सहसा एतयोर्न शक्नोमि निवेदयितुम्। राजा दुष्यन्तः अनसूयामपि अनुगतो मदीयस्तर्कः नयि स्वाभिप्रायेण मे दर्शनम् इत्यु अवोचत्। तत्र अनसूया शकुन्तलां दृष्ट्वा राज्ञः दुष्यन्तस्य दर्शनात् परं भवतः मनोविकारः भवत्याः मनोविकारः लक्ष्यते, किं जातम् इति अपृच्छत्। तदा राजा अपि अचिन्तयत् अनसूया अपि मम चिन्तनानुरोधेन चिन्तनानुगुणमेव चिन्तयति, केवलं न हि स्वाभिप्रायेण मे दर्शनम्, केवलम् आत्माभिप्रायेणैव मम ज्ञानम्। दर्शनम् इत्यस्य ज्ञानमित्यर्थः। आत्माभिप्रायेणैव मम ज्ञानम् इत्युक्ते केवलम् अहमेव एवं न संभावयामि। राजा कथयति अहमेव केवलं शकुन्तला विषये इत्थं न संभावयामि, अथवा अहमेव शकुन्तलायां विरहितः अनुरक्तः इति न, तस्याः शकुन्तलायाः अपि मयि अनुरागः अस्ति इति अनसूयायाः वचनमपि अत्र स्पष्टयति। तदा शकुन्तला बलवान् खलु मे अभिनिवेशः, मम अभिनिवेशः आग्रहः बलवान् अस्ति, द्वैधीभावः। इदानीमपि सहसा एतयोः निवेदयितुं न शक्नोमि। मम अन्तरङ्गं दुष्यन्ते विद्यमानम् अनुरागं प्रियसख्योः एतयोः निवेदयितुम् अहं न शक्नोमि। अतः कश्चन विलक्षणः भावः मयि वर्तते। यतोहि एतादृशपरिस्थितौ ज्वराधिक्यमस्ति, मनः अत्यन्तं असहजस्थितिः इति उच्यते खलु, असहजस्थितौ अस्ति। तादृश्यां स्थितौ आत्मनः क्लेशं यः कोऽपि जनः मित्रजने निवेदयति, तथा निवेदयितुमपि इदानीं मित्रजने निवेदयितुमपि शकुन्तला न शक्नोति इति शकुन्तलायाः एव आश्चर्यं भवति। किमर्थम् एवं मम इदानीमपि सहसा एतयोः अहं निवेदयितुं न शक्नोमि। प्रियं वदा कथयति सखी शकुन्तले सुष्ठु एषा भणति। एषा इत्युक्ते अनसूया सत्यं वदति। किम् आत्मनः आतङ्कम् उपेक्षसे, किमात्मनः आतङ्कम् उपेक्षसे। किम् इत्युक्ते किमर्थं त्वम् आत्मनः स्वस्य आतङ्कं दुःखम् उपेक्षसे, नेग्लेक्ट् करोषि, उपेक्षां करोषि।
अनुदिवसं खलु परिहीयसे अंगैः दिने दिने अंगैः त्वं परिहीयसे क्षीणा भवसि परिहीयसे नाम ओहात्यागे क्षीणा भवसि इत्यर्थः अनुदिनं दिने दिने शरीर अंगैः शरीरेण अथवा अवयवैः क्षीणा जायमाना वर्तसे केवलं लावण्यमयी छाया त्वां न मुञ्चति शरीरेण शरीरपुष्ट्या त्वं ह्रियमाणः वर्तसे केवलं लावण्यमेकं शरीरस्य लावण्यं कान्तिः सौन्दर्यम् एकम् अवशिष्टमस्ति शरीरे सौन्दर्यस्य ह्रासो न जातः किन्तु शरीरपुष्टेः ह्रासः दिने दिने जायमानः अस्ति किमर्थम् उपेक्ष्यसे उपेक्ष्यसे इत्युक्ते तत्र कारणं किमर्थं न वदसि व्याधेः पीडायाः इति राजा शृणोति पादपान्तरितः राजा एतयोः सम्भाषणं सम्यक् शृणोति शृण्वन् अवितथमाह प्रियं वद अवितथमाह अवितथम् इत्युक्ते सत्यमित्यर्थः सत्यम् अवितथम् आह तथा हि शकुन्तलां सोऽपि कथयति शकुन्तलायाः अङ्गैः ह्रासः कथमस्ति इति निरूपयति राजा दुष्यन्तः इदानीं क्षामक्षामकपोलमाननमुरः काठिन्यमुक्तस्तनं मध्यः क्लान्ततरः प्रकामविनता वंसौ छविः पाण्डुरा शोच्या च प्रियदर्शना च मदनक्लिष्टेयमालक्ष्यते पत्राणामिव शोषणेन मरुता स्पृष्टा लता माधवी क्षामक्षामकपोलम् आननम् उरः काठिन्यमुक्तस्तनं मध्यः क्लान्ततरः प्रकामविनतौ अंसौ छविः पाण्डुरा शोच्या च प्रियदर्शना च मदनक्लिष्टा इयम् आलक्ष्यते पत्राणाम् इव शोषणेन मरुता स्पृष्टा लता माधवी इति पदच्छेदः अन्वयः उरः क्षामक्षामकपोलमाननम् एवं न आननं क्षामक्षामकपोलम् उरः काठिन्यमुक्तस्तनं मध्यः क्लान्ततरः अंसौ प्रकामविनतौ छविः पाण्डुरा शोच्या च प्रियदर्शना च मदनक्लिष्टा इयम् आलक्ष्यते अथवा इयं मदनक्लिष्टा आलक्ष्यते शोषणेन लता माधवी लता इव पत्राणां शोषणेन मरुता स्पृष्टा पुनः अन्वयः उच्यते आननं क्षामक्षामकपोलम् उरः काठिन्यमुक्तस्तनं मध्यः क्लान्ततरः अंसौ प्रकामवनितौ छविः पाण्डुरा शोच्या च प्रियदर्शना च इयं मदनक्लिष्टा आलक्ष्यते माधवी लता इव शोषणेन पत्राणां शोषणेन मरुता स्पृष्टा शकुन्तलायाः अवयवाः क्षीणाः इति उक्तम् इदानीं क्षीणाः अवयवाः राज्ञा दृष्टाः प्रतिपाद्यन्ते आननं लपनं मुखं वदनं क्षामक्षामकपोलम् क्षामक्षाम अतिक्षाम इत्यर्थः क्षामक्षाम इत्युक्ते क्षामतरौ क्षामञ्च क्षामक्षामे कपोले क्षामक्षामे च
ते कपोले च क्षामक्षामकपोले क्षामक्षामकपोले अथवा क्षामक्षामे कपोले यस्य तत् क्षामक्षामकपोलम् आननं मुखे कपोलभागः क्षामतरः जातः क्षीणतरः जातः कृशः जातः कृशतरः जातः कपोलद्वयमपि अतः क्षामपदं द्विवारं प्रयुक्तं तत्र अत्यन्तकृशत्वं प्रतिपादयितुं कृशतरौ कपोलशब्दः पुंसि अस्ति अतः पुल्लिङ्गे समासः करणीयः कपोलः क्षामश्च क्षामश्च क्षामौ क्षामक्षामौ कपोलौ यस्य तत् क्षामक्षामकपोलं बहुव्रीहिसमासः क्षामक्षामौ कपोलौ यस्य तत् क्षामक्षामकपोलम् आननम् इत्यस्य विशेषणं तर्हि मुखम् एतादृशमस्ति मुखे विद्यमानौ कपोलौ कृशतरौ वर्तेते उरः नाम वक्षस्थलं काठिन्यमुक्तस्तनं काठिन्येन मुक्तः स्तनः यस्य तत् काठिन्यमुक्तस्तनं मध्यः क्लान्ततरः मध्यः नाम श्रोणिभागः क्लान्ततरः श्रान्तः वर्तते श्रमयुक्तः वर्तते निस्तेजः वर्तते क्लमयुक्तः वर्तते क्लान्तता इत्युक्ते निस्तेजसत्वं तस्य किं वक्तव्यं दुर्बलम् इत्यर्थः श्रोणिः दुर्बला वर्तते कटिप्रदेशः दुर्बला वर्तते मध्यः क्लान्ततरः अंसौ प्रकामविनतौ अंसौ इत्युक्ते भुजौ भुजौ प्रकामविनतौ नाम भुजयोः उच्छूनत्वं नष्टमस्ति उच्छूनत्वं नाम स्टिफ्नेस् तन्नष्टमस्ति विनतौ स्तः अंसौ भुजौ अधः नाम पतितौ इव एव विनतौ स्तः छविः पाण्डुरा छविः नाम कान्तिः शरीरस्य कान्तिः पाण्डुरा वर्तते पाण्डुरा नाम वेलुचुकुन्दी वेलुच् इति उच्यते वा श्वेतरक्तस्तु पाण्डरः श्वेतरक्तवर्णः पाण्डरः इति उच्यते श्वेतरक्तस्तु पाण्डरः शरीरस्य स्वाभाविकवर्णः परिवर्तितः अस्वाभाविकः वर्णः इत्युक्ते श्वेतरक्तवर्णः अधिकतया रक्तस्य न्यूनता भवति चेत् शरीरे यथा वर्णव्यत्ययः भवति तथा वर्णव्यत्ययः अत्र उक्तः पाण्डरः इत्युक्ते सः श्वेतभागः दृश्यते मुखे शरीरे श्वैत्याधिक्यं भवति शैत्याधिक्यं न श्वैत्याधिक्यं भवति श्वैत्याधिक्यम् उच्यते छविः पाण्डुरा इत्यनेन तत् व्याधिविशेषः रोगः कश्चन भवति चेदेव एतादृश शरीरवर्णव्यत्ययः जायते अतः कालिदासः अत्र वैद्यः इति ज्ञातव्यं वैद्यकं ब्रवीति शरीरस्य व्याधिचिह्नानि निरूपयन् अस्ति शोचा च प्रियदर्शना च पुनः अस्याः मनसः स्थितिः अत्र उच्यते शोच्या शोचनीयस्थितौ वर्तते एषा शोचनीया वर्तते प्रियदर्शना च हृद्यदर्शना अपि वर्तते परस्परं विरोधः शोचनीयस्थितौ अस्ति तथापि दर्शनीया अस्ति अस्याः स्थितिः शोचनीया तथापि दर्शनीया अस्ति दर्शनीया इत्युक्ते द्रष्टुं योग्या दर्शनीया वर्तते
प्रियदर्शन दर्शनीय इत्युक्ते प्रियदर्शन प्रियदर्शन इत्युक्ते प्रियं दर्शनं यस्याः सा प्रियदर्शन बार बार देखना है ऐसा लग रहा है यद्यपि शोच्या वर्तते तथापि प्रियदर्शन शोच्या भवति चेत् प्रियदर्शन वस्तुतः न भवति सामान्यपदार्थाः यदि शोचनीयस्थितौ वर्तन्ते तर्हि ते पदार्थाः द्रष्टव्याः इति भावः न आयाति किन्तु शकुन्तलायाः तथा लावण्यातिशयः अत्र ज्ञातव्यः शोचनीयस्थितौ अस्ति तथापि प्रियदर्शना वर्तते इति अत्र विरोधालङ्कारोऽपि वर्तते परस्परं विरोधः शोच्या भवति चेत् प्रियदर्शना न भवति प्रियदर्शना भवति चेत् शोच्या न भवति इति विरोधः शोच्यानुकम्पार्हा इति तदाभासः तर्हि शोच्या इति शब्दस्य अनुकम्परूप अर्थम् अनुकम्पार्हा अस्ति इति अर्थं स्वीकृत्य तस्य विरोधस्य परिहारः करणीयः विरोधालङ्कारः इत्युक्ते विरोधाभासालङ्कारः इत्यर्थः विरोधाभासालङ्कारः इत्युक्ते आभासमानविरोधः अस्ति चेत् विरोधाभासालङ्कारः आभासत्वे विरोधस्य विरोधाभास उच्यते इति लक्षणम् आभासमानः विरोधः स्यात् शाश्वतिकः विरोधः न विरोधालङ्कारः अथवा न विरोधाभासालङ्कारः आभासमानः विरोधः प्रकृतस्थले शोच्या प्रियदर्शन इति धर्मद्वयं शकुन्तलायाम् उक्तं परस्परं विरुद्धं तस्य विरोधस्य आभासत्वं कथम् इति चेत् शोच्या इति शब्दस्य अर्थः अन्यः स्वीकरणीयः अनुकम्पार्हा इति अनुकम्पार्हा अस्ति तस्याम् अनुकम्पः भवति अवलोकनेन इति अनुकम्पार्हा प्रियदर्शनापि भवति इत्थं विरोधः आभासिकः परिहारयोग्यः परिह्रियमाणः विरोधः अस्ति चेत् विरोधाभासालङ्कारः इति उच्यते शाश्वतिकः विरोधः चेत् सः न अलङ्कारः अग्निः शीतः विरोधः वर्तते सः विरोधः शाश्वतिकः तस्मात् तत्र अलङ्कारो नास्ति मदनक्लिष्टा इयं मदनक्लिष्टा मदनेन मन्मथेन कामेन क्लिष्टा क्लेशमापन्ना वर्तते लक्ष्यते माधवीलता लता विशेषः पूर्वमपि उक्तं माधवीलता इव पत्राणां शोषणेन पत्राणां दलानां शोषणेन शोषणेन इत्युक्ते शोषकेण मरुता वायुना स्पृष्टा अस्ति कृतस्पर्शा अस्ति इति अन्वयार्थः ज्ञातः पुनः नोच्यते अपेक्षते चेत् रेकार्ड् अस्ति तर्हि शकुन्तलायाः अवयवान् क्षीणान् अत्र प्रस्तौति राजा दुष्यन्तः तस्य अवयवस्य क्षीणता मदनाविर्भावेन जाता वर्तते मदनाविर्भावस्य कारणं तु दुष्यन्ते तस्याः शकुन्तलायाः अनुरागातिशयः उत्पन्नः अनुरागातिशयः कारणम् अनवरतं निद्राम् आहारक्रियाञ्च विहाय तमेव चिन्तयन्ती शकुन्तला इत्थं क्षीणा अभूत् क्षाम कपोलम् आननं तत्र कपोलयोः क्षीणता अनेन सूचिता पुनः उरः काठिन्यमुक्तमस्ति काठिन्यमुक्तस्तनमस्ति क्लान्ततरः मध्यः अंसौ भुजौ अपि किमस्ति विनतौ प्रकामं पूर्णतया विनतौ स्तः वर्णः पाण्डरवर्णः प्रियदर्शना शोच्या च वर्तमाना शकुन्तला मदनक्लिष्टा आलक्ष्यते पुनः वायुः नद्याः तीरे वर्तते अतः वायुः अपि स्पृशति सः वायुः कीदृशः पत्राणां शोषकः हरित्पत्राणि शुष्यन्ति वायुः
असकृतवायुस्पर्शेण शुष्यन्ति तादृशः वायुः येनां स्पृशति तेन अस्याः अपि शरीरस्य शोषणं जायते इत्यर्थः ड्रै शोषणं जायते इति अस्याः स्थितिं शकुन्तलायाः स्थितिं राजा अवोचत् शकुन्तला सखी कस्य वा अन्यस्य कथयिष्यामि आयासयित्री इदानीं वां भविष्यामि अन्यस्य कस्य कथयिष्यामि मदीयां स्थितिम् अन्यस्य कस्य कथयिष्यामि अन्यस्य कस्य इत्युक्ते अन्यं कं प्रति इति द्वितीयार्थे षष्ठी अन्यं कं प्रति अहं कथयिष्यामि मम आत्मीयौ सख्यौ द्वे भवत्योः सकाशे एव मम क्लेशो वा सुखं वा दुःखं वा निवेदनीयमस्ति अतः इदानीं वाम् आयासयित्री भविष्यामि वां नाम युवयोः वां युवयोः आयासयित्री आयासजनिका अहं भविष्यामि आयासः इत्युक्ते प्रयासः किमित्युक्ते टयर्ड् श्रमजनयित्री श्रमदायिनी अहं भविष्यामि उभे अत एव खलु निर्बन्धः स्निग्धजनसंविभक्तं हि दुःखं सख्यवेदनं भवति अरे अत एव उच्यतामिति निर्बन्धः क्रियमाणः अस्ति कः क्लेशः उच्यतामिति आवयोः सकाशे एव भवति वदेत् अत एव आवाभ्याम् उच्यते वदतु इति किमर्थं स्निग्धजनसंविभक्तं हि दुःखं सह्यवेदनं भवति यत्किमपि दुःखमस्ति चेत् सुहृत्सु मित्रेषु निवेद्यमानं सत् तद्दुःखं न्यूनं भवति सहनयोग्यं भवति असहनीयमपि दुःखं मित्रेषु निवेद्यमानं सहनीयतां प्राप्नोति अयं लोकनियमः तस्मात् यदस्ति तद्दुःखं निवेद्यतां तेन दुःखभारः अपि तव न्यूनः भवति इति इदं वाक्यम् इम्पार्टेण्ट् परीक्षादृष्टि स्निग्धजनसंविभक्तं हि दुःखं सह्यवेदनं भवति स्निग्धजने संविभक्तं स्निग्धजने इत्युक्ते स्नेहितेषु मित्रेषु संविभक्तम् इत्युक्ते कृतं शेर् कृतं संविभक्तम् उक्तम् अथवा किमस्ति उक्तं प्रकाशितं बाण्टितं संविभक्तं दुःखं संविभक्तं किं दुःखं सह्यवेदनं भवति दुःखं सह्यवेदनं भवति सह्यं वेदनं यस्य तत् सह्यवेदनं दुःखं कीदृशं भवति सह्यवेदनं भवति दुःखस्य या वेदना अस्ति सा सोढुं शक्या भवति इति दुःखभारः अधिकः भवति कमपि जनं न वदति चेत् अन्तः एव तद् दुःखम् अग्निरूपेण दहति तं मनुष्यम् अतः सर्वोऽपि बन्धुः दुःखितं जनं किं वदति अरे भवतः दुःखं किमस्ति वदतु भो वदतु शृणुमः इति वदति ओके कश्चित् यदि न वदति तर्हि तस्य हानिः जातस्य दुःखस्य अन्येषु सुहृत्सु यदि अनुच्यमाने सः स्वयमेव इतोपि दुःखम् अनुभवति अतः दुःखभारः कदा न्यूनतां गच्छति मित्रे उक्ते सति अतः तव दुःखं किं वदतु इति अद्य एतावत् उक्त्वा उपसंहरामः शुभम् सुकृति जनहृति परिलसित शुभवरद
परिलसित काव्य मनोज्ञ भाषा।